ॐ रत्नसानुसरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं दिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितम् बाललोचन चातपावकदग्धमनमदविग्रहम् भास्मदिग्धकलेवरम् भवनाशिनम् भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारणमुखचर्मकृतोत्तरीय मनोहरम् पंकजासन पद्मलोचन पूजितांगि सरोरुहम् देवसिद्धतरङ्गिणे करसिक्तशीत जटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलेश्वर कुण्डलं रसवाहनम् नारदादिमुनीश्वरस्तुत वैभवम् भुवनेश्वरम् अन्धकान्तकमाश्रितापरपादपं समरान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षनादशकम् भगवक्षिहरम् भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुहामकलेवरम् श्वेतनीलगलम् परस्वतधारिणम् मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः देहजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशिनम् त्रिगुणात्मकम् त्रिविलोचनम् भुक्तिमुक्तिफलप्रदम् निखिलागसङ्गनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चताम् निधिमक्षयम् हरिरम्बरम् सर्वभूतपतिम् परात्परमप्रमेयमनुपमम् भूमिवारिण्य भूतासन सोमपालित स्वाङ्कृतिम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विष्णुसृष्टिविधायिनम् पुनरेव पालन तत्परम् सन्धरन्तमतप्रपञ्चमशेष लोकनिवासिनम् क्रीडयन्त महर्निशम् गणनाथ योध समावृतम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः रुद्रम् पशुपतिम् स्थाणम् नीलकण्ठमुमापतिम् नमामि शिरसा देवम् किं नु मृत्यो करिष्यति कालकण्ठम् कलामूर्तिम् कालाग्निम् कालनादनम् नमामि शिरसा देवम् किं नु मृत्यो करिष्यति नीलकण्ठम् वेरुपाक्षम् निर्मलम् निरुपद्रवम् नमामि शिरसा देवम् किं नु मृत्यो करिष्यति वामदेवम् महादेवम् लोकनाथम् जगद्गुरुम् नमामि शिरसा देवम् किं नु मृत्यो करिष्यति देवदेवम् जगन्नाथम् देवेश वृषभध्वजम्